शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सौषुप्ताध्यासमधिकृत्य विचारः प्रवर्तते। तत्र सुषुप्तौ अयं गजः इत्यादिषु प्रतीतिषु इदमंशः गजांशः इति द्वयोरप्यंशयोः अध्यस्तत्वं सिद्धान्तिना स्वीकृतमस्ति। तत्र कश्चन पूर्वपक्षी एवमाशङ्केत, जाग्रद्भ्रमे जाग्रत्काले इदं रजतम् इति यदा भ्रमो भवति तत्र इदमंशस्य अध्यासो न भवति। इदमंशः अधिष्ठाने एव वर्तते। सुप्तावेव इदमंशो वर्तते। केवलस्य रजतांशस्य तत्र अध्यासो भवति। तस्मिन् रजते सामानाधिकरण्येन सुप्तौ वर्तमानः इदमंशः भाति। तथा इदं रजतम् इति प्रतीतिर्भवति इति दृष्टान्तः। यदि दृष्टान्तस्थले एवं वर्तते तर्हि स्वाप्नाध्यासे कथम् अंशद्वयस्यापि अध्यासः अभ्युपगन्तुं शक्यते इति पूर्वपक्षी चोदयेत्। तत्र वयमेवम् उत्तरं दद्मः। जाग्रद्दशायामपि शुक्तीदङ्कारविलक्षणस्य प्रातीतिकस्यैव रजतेदङ्कारस्य भानाभ्युपगमाच्च इति संक्षेपशारीरकरीत्या इदमुत्तरम्। संक्षेपशारीरककारमते इदं रजतम् इत्यत्र इदं रजतम् इति प्रतीतौ यः इदमंशो भासते सः शुक्तिगतः इदमंशो न। शुक्तिगतः इदमंशः अध्यासेन भासते। किं तर्हि इति चेत् तत्र शुक्तीदमंशात् भिन्नः अन्यः एव इदमंशः अध्यस्तः कल्प्यते। सः अध्यस्तः इदमंशः रजते भासते इति तैरङ्गीक्रियते। संक्षेपशारीरककारैरङ्गीक्रियते। तस्मात् जाग्रद्दशायामपि शुक्तीदङ्कारविलक्षणस्य सुप्तौ यः इदमंशो वर्तते तद्विलक्षणस्य प्रातीतिकस्य एव रजतेदङ्कारस्य भानाभ्युपगमात् इत्युक्ते जाग्रद्भ्रमस्थले अपि
दृष्टान्तस्थले अपि द्वयोरप्यंशयोः अध्यस्तत्वं स्वीक्रियते इति चेत् स्वप्नस्थले स्वाप्नभ्रमे अंशयोर्द्वयोरप्यध्यस्तत्वकल्पने कापि क्षतिर्नास्ति इत्यभिप्रायः। तत्र संक्षेपशारीरककाराणाम् इदं वचनं वर्तते, अध्यस्तमेव हि परिस्फुरति भ्रमेषु इति न्यायात्। भ्रमेषु अध्यस्तम् एव परिस्फुरति इति तैः कश्चन न्यायः अङ्गीक्रियते। इदं संक्षेपशारीरकवचनं। भ्रमे यद्यद् भासते तत्सर्वम् अध्यस्तमेव इति। इत्युक्ते भ्रमे भासमानः रजतांशः इदमंशश्च अंशद्वयम् अपि अध्यस्तम् एव भवति। तस्मात् शुक्तौ यः अनध्यस्तः इदमंशो वर्तते, शुक्तौ यः सत्यः सत्यभूतः इदमंशो वर्तते, अकल्पितः इदमंशो वर्तते, सः इदं रजतम् इति प्रतीतौ न भासते। कुतः इति चेत् तत् सः अध्यस्तः अंशो नास्ति। तस्मात् इदं रजतम् इति प्रतीतौ भासमानः कश्चन अन्यः अध्यस्तः इदमंशः कल्पनीयो भवति इति तेषां मतम्। तस्मात् जाग्रद्दशायामपि इत्थमङ्गीक्रियते इति चेत् स्वप्नदशायां स्वप्नावस्थायाम् अंशद्वययोः अध्यस्तत्वकल्पने कोऽपि दोषः नास्ति इति दत्तोत्तरं भवति। किन्तु केषाञ्चिदन्येषां वेदान्तिनामेव मते तथा न कल्प्यते। केषाञ्चिदन्येषां मते संक्षेपशारीरककारमते इत्थं, केषाञ्चिदन्येषां मते शुक्तौ वर्तमानः एव इदमंशः इदं रजतम् इति प्रतीतो भासते इति कल्प्यते। तेषां मते कथं समाधानम् इति पृच्छते चेत् तत्र इदमुच्यते, शुक्तिदमंशभानपक्षे अपि न इदमंशसत्यत्वम् अध्यासे प्रयोजकम्। शुक्तिदमंशभानपक्षे अपि इत्युक्ते येषां मते शुक्तौ वर्तमानः एव इदमंशः इदं रजतम् इति प्रतीतो भासते। इत्युक्ते संक्षेपशारीरकभिन्नानां केषाञ्चिन् वेदान्तिनां मते, केषाञ्चिदाचार्याणां मते, तेषां मते अपि इदमंशसत्यत्वम् अध्यासे प्रयोजकं न भवति। शुक्तौ यः इदमंशः वर्तते, इदं रजतम् इत्यत्र यः इदमंशो वर्तते, तस्य सत्यत्वम् अध्यासे प्रयोजकं न भवति। इत्युक्ते अध्यासे इदमंशस्य सत्यत्वम् अपेक्षितं नास्ति। इदमंशस्य सत्यत्वे सत्येव इदं रजतम् इति प्रतीतिर्भवति इति तैरपि नाङ्गीक्रियते। कुतः इति चेत् इदमंशस्य सत्यत्वम् अध्यासे प्रयोजकं न भवति, किन्तु अधिष्ठानसत्यत्वं, केवलस्य अधिष्ठानस्य सत्यत्वम् अध्यासे प्रयोजकं भवति। इदमंशस्य सत्यत्वम् अध्यासे प्रयोजकम् इति नाङ्गीक्रियते। यदि इदमंशः सत्यः नास्ति चेदपि तत्र रजतप्रतीतिर्भवितुमर्हति, तत्र अध्यासो भवितुमर्हति। अधिष्ठानसत्यत्वम् अध्यासे अपेक्षितम्। अधिष्ठानसत्यत्वमात्रम् अध्यासस्य प्रयोजकं भवति।
अध्यासे कारणं भवति, न तु इदमंशस्य सत्यत्वम्। अधिष्ठानं च तत्र अज्ञातं शुक्तिचैतन्यम् इव अत्रापि साक्षिचैतन्यं विद्यते एव इति उपपादितम्। तस्मात् अत्र इत्युक्ते स्वाप्नाध्यासस्थले अयं गजः इति प्रतीतौ इदमंशस्य सत्यत्वं नापेक्षितम्। तस्मात् अयं गजः इत्यत्र अंशद्वययोः अपि अध्यस्तत्वकल्पने कोऽपि दोषः नास्ति इत्यायाति। यथा तत्र इत्युक्ते दृष्टान्तस्थले अधिष्ठानं शुक्तिचैतन्यं वर्तते, तत्र शुक्तिचैतन्यम् अधिष्ठानम् इति स्वीक्रियते। शुक्तिचैतन्यम् इत्युक्ते शुक्तित्वावच्छिन्नं चैतन्यं, शुक्त्यंशावच्छिन्नं चैतन्यं दृष्टान्तस्थले अधिष्ठानमिति स्वीक्रियते। तत्र अधिष्ठानं किम् अधिष्ठानम्? अज्ञातं शुक्तिचैतन्यम्, अज्ञातं शुक्तिचैतन्यम् इत्युक्ते अज्ञानेन आवृतं शुक्त्यवच्छिन्नं चैतन्यम्, तत् अधिष्ठानम् इति अङ्गीक्रियते दृष्टान्तस्थले। तदेव अध्यासे प्रयोजकं भवति। तथैव अत्रापि दार्ष्टान्तस्थले अपि स्वाप्नाध्यासस्थले अपि साक्षिचैतन्यम् अधिष्ठानम्। साक्षिचैतन्यम् इत्युक्ते अहङ्कारोपहितं मूलाज्ञानावृतत्वोपहितं वा चैतन्यम् इति अभिप्रायः। अत्र साक्षिचैतन्यम् इत्युक्ते शुद्धचैतन्यम् इति न चिन्तनीयं, कूटस्थचैतन्यम् इति न चिन्तनीयं, किन्तु अहङ्कारोपहितं चैतन्यं। तत्र मतद्वयम् अस्माभिरुक्तम्। एकस्मिन् मते अहङ्कारोपहितं चैतन्यम् इत्युक्ते अन्तःकरणोपहितं चैतन्यम्, अपरस्मिन् मते मूलाज्ञानावृतत्वोपहितं चैतन्यं, मूलाज्ञानावच्छिन्नं चैतन्यं ब्रह्मचैतन्यम्। एतद्द्वयमपि साक्षिचैतन्यम् इत्यनेन विवक्षितं भवति। साक्षिचैतन्यं विद्यते, अत्र अधिष्ठानत्वेन साक्षिचैतन्यं विद्यते। तत् साक्षिचैतन्यं सत्यं भवति, तस्य सत्यत्वम् एव अध्यासस्य प्रयोजकं भवति। तस्मिन् साक्षिचैतन्ये अंशद्वयस्यापि अध्यासः उपपद्यते इति कृत्वा अंशद्वययोः अध्यासकल्पने दोषः नास्ति इति उपपादितम्। तस्मान्न पक्षद्वयेपि काप्यनुपपत्तिः। तस्मात् पक्षद्वये अपि अनुपपत्तिर्नास्ति। पक्षद्वये इत्युक्ते अहङ्कारोपहितम् अन्तःकरणोपहितं जीवचैतन्यं, मूलाज्ञानोपहितं ब्रह्मचैतन्यम् इति पक्षद्वये अपि अयं गजः इति प्रतीतौ अंशद्वयस्यापि कल्पितत्वाङ्गीकारे काप्यनुपपत्तिर्नास्ति। अयं गजः इति प्रतीतौ अंशद्वयस्यापि कल्पितत्वाङ्गीकारे कोऽपि दोषः नास्ति, काप्यनुपपत्तिर्नास्ति। तस्मात् तत्र अयं गजः इति प्रतीतिः भवितुमर्हति। पूर्वपक्षिणा यः दोषः प्रदर्शितः आसीत्, तत्र एकस्मिन् पक्षे अहं गजः इति प्रतीतिः स्यात्,
अंतःकरणोपहितं जीवचैतन्यम् अधिष्ठानमिति पक्षे अहं गजः इति प्रतीतिः स्यात्। अपरस्मिन् पक्षे केवलं गजः इति प्रतीतिः स्यादिति पूर्वपक्षिणा दोषः प्रदर्शितः आसीत्। तादृशः दोषः अत्र नास्ति इत्येतद् उपपादितं भवति। अत्र च स्वाप्निकपदार्थभोक्ता तैजस इत्युच्यते। अत्र इत्युक्ते स्वप्नावस्थायां स्वाप्निकपदार्थभोक्ता यः स्वाप्निकपदार्थानां भोक्ता भवति, स्वप्नविषयाणां भोक्ता भवति, सः तैजसः इत्युच्यते। शास्त्रे तस्य तैजससंज्ञा प्रसिद्धा वर्तते। स्वप्नस्थानोऽन्तः प्रज्ञः इति द्वितीयः पादः उक्तो वर्तते। प्रविविक्तभुक्तैजसः द्वितीयः पादः। स्वप्नस्थानोऽन्तः प्रज्ञः सप्तांग एकोनविंशतिमुखः प्रविविक्तभुक्तैजसो द्वितीयः पादः इति माण्डूक्योपनिषदि वर्तते। तत्र माण्डूक्योपनिषदि अस्य तैजसत्वम् उक्तं वर्तते। तैजसः इत्युच्यते। तैजसः इति संज्ञा अस्य कथमुपपद्यते इत्यत्र हेतुद्वयं प्रदर्श्यते। पित्ताख्यतेजःप्रधानकत्वात् अस्मिन् तैजसे पित्ताख्यं तेजः प्राधान्येन वर्तते। तेजः प्राधान्येन वर्तते। कीदृशं तेजः इत्युक्ते पित्ताख्यं तेजः। तत्र वातः वातपित्तकफादि धातुत्रयमुच्यते खलु, दोषत्रयमुच्यते। तत्र पित्ताख्यं तेजः प्राधान्येन वर्तते। यदा अस्माकं शरीरे पित्ताख्यं तेजः उद्रिक्तो भवति, आधिक्येन भवति, तदा प्रायः स्वप्नः अनुभूयते इति प्रायः प्रसिद्धं वर्तते। तस्मात् पित्ताख्यतेजः प्रधानकत्वात् तैजसः इत्युच्यते। इति तैजसत्वे एकः हेतुः। अपरोपि हेतुः उच्यते। आदित्यादिज्योतिरन्तरेणापि भासकत्वादिति वा। एवं अपरः हेतुर्दीयते। प्रथमः हेतुः प्रायः केभ्यश्चिन्न रोचेत, तस्मात् द्वितीयः हेतुरुच्यते। आदित्यादिज्योतिरन्तरेणापि भासकत्वात् इत्युक्ते बृहदारण्यकोपनिषदि आत्मनः स्वयं ज्योतिष्ठप्रतिपादनार्थं स्वप्नावस्था आश्रिता वर्तते। स्वप्नावस्थामधिकृत्य तत्र श्रूयते अत्रायं पुरुषः स्वयं ज्योतिर्भवतीति। अत्र इत्युक्ते स्वप्नावस्थायाम् अयं पुरुषः स्वयं ज्योतिर्भवति इति। स्वप्नावस्थामाश्रित्य आत्मनः स्वयं ज्योतिष्ठं प्रदर्श्यते। तत्र यद्यपि वस्तुतः जाग्रदवस्थायामपि आत्मा स्वयं ज्योतिरेव भवति, किन्तु जाग्रदवस्थायां बाह्यज्योतिषां सत्त्वे
आत्मनः स्वयं ज्योतिष्ठं स्पष्टतया अवगन्तुं न शक्यते। जनाः एवं चिन्तयेयुः, बाह्यानि ज्योतिंषि सन्ति, आदित्यादीनि ज्योतिंषि सन्ति, तान्येव ज्योतिंषि विषयान् अवभासयन्ति इति वा, इन्द्रियाण्येव विषयाणाम् अवभासकानि भवन्ति इति वा जनाः चिन्तयेयुः। तस्मात् आत्मनः स्वयं ज्योतिष्ठज्ञानार्थं काचित् तादृशी स्थितिरवलम्बनीया भवति, तादृशी अवस्था अवलम्बनीया भवति यत्र बाह्यज्योतिषाम् अभावो वर्तते। तादृशी अवस्था भवति स्वप्नावस्था। स्वप्नावस्थायां बाह्यानि ज्योतिंषि न वर्तन्ते, तत्र सूर्यादीनि बाह्यज्योतिंषि न सन्ति, अपि च इन्द्रियाणि अपि स्वप्नावस्थायां न भवन्ति। मनः अपि विषयाकारेण परिणतं तिष्ठति। मनः अपि स्वप्नावस्थायां विषयाकारेण परिणतं तिष्ठति इति कृत्वा मनः अपि स्वप्नावस्थायां विषयाणां भासकं भवितुं नार्हति। तस्मात् स्वप्नावस्थायां विषयाणां भासकं किं वर्तते इति चेत् तत्र आत्मा एव भासकः इति अङ्गीकार्यं भवति। कुतः? तत्र अन्यानि ज्योतिंषि न सन्ति इत्यतः। एवं स्वप्नावस्थायाम् आत्मनः स्वयं ज्योतिष्ठं सिद्ध्यति इति कृत्वा बृहदारण्यकवाक्यं ब्रूते, बृहदारण्यकश्रुतिर्ब्रूते अत्रायं पुरुषः स्वयं ज्योतिर्भवतीति। तदेव अभिप्रेत्य इदानीमुच्यते आदित्यादिज्योतिरन्तरेणापि भासकत्वात्। तैजसः आदित्यादिज्योतिरन्तरेणापि आदित्यादिज्योतिंषि विना अपि भासको भवति, स्वाप्नविषयाणां भासको भवति इत्यतः स्वप्नावस्थाभिमानी आत्मा तैजसः इत्युच्यते। इत्थं स्वप्नावस्था उपसंहृता भवति, स्वप्नावस्थाविचारः उपसंहृतो भवति। इदानीं सुषुप्त्यवस्था विव्रियते। एवं जाग्रत्स्वप्नभोगद्वयेन शान्तस्य जीवस्य तदुभयकारणकर्मक्षये ज्ञानशक्त्यवच्छिन्नस्य सवासनस्यान्तःकरणस्य कारणात्मना अवस्थाने सति विश्रामस्थानं सुषुप्त्यवस्था। एवं पूर्वोक्तरीत्या जाग्रत्स्वप्नभोगद्वयेन शान्तस्य जीवस्य, जाग्रत्स्वप्नभोगद्वयेन, जाग्रद्भोगेन स्वाप्नभोगेन च जीवः शान्तो भवति। यदा जीवः शान्तो भवति तदा सः विश्रामस्थानं गन्तुमिच्छति, विश्रान्तिं प्राप्तुमिच्छति। तदुभयकारणकर्मक्षये तदानीं तदुभयकारणकर्मणः क्षयो भवति। तदुभयकारणम् इत्युक्ते कारणं यत् कर्म वर्तते, जाग्रद्भोगप्रदं कर्म
स्वप्नभोगप्रदं च कर्म यद्वर्तते तस्य क्षयो भवति। इत्युक्ते तदानीं जाग्रत्स्वप्नभोगप्रदं कर्म न भवति। कर्मणः क्षयो भवति। इत्युक्ते तस्मिन् काले जाग्रद्भोगप्रदानि कर्माणि स्वाप्नभोगप्रदानि कर्माणि च परिपाकं न प्राप्नुवन्ति। तस्मिन् काले कर्माणि वस्तुतः वर्तन्ते, किन्तु तस्मिन् काले तानि कर्माणि परिपाकदशां न प्राप्नुवन्ति इत्यभिप्रायः, फलं न उत्पादयन्ति इत्यभिप्रायः। तदुभयकारणकर्मक्षये ज्ञानशक्त्यवच्छिन्नस्य सवासनस्य अंतःकरणस्य कारणात्मना अवस्थाने सति ज्ञानशक्त्यवच्छिन्नम् अंतःकरणम् इत्यनेन अत्र सूक्ष्मशरीरं विवक्षितम्। केवलम् अंतःकरणं न विवक्षितं, सूक्ष्मशरीरं विवक्षितम्। सूक्ष्मशरीरे वस्तुतः शक्तिद्वयं वर्तते, शक्तित्रयमित्यपि वक्तुं शक्यते। इदानीं संक्षेपेण शक्तिद्वयम् इति स्वीकुर्मः। ज्ञानशक्तिः, क्रियाशक्तिः इति। तत्र क्रियाशक्तिप्रधानः अंशः प्राणाः भवन्ति, पञ्चप्राणाः। ज्ञानशक्तिप्रधानः अंशः इत्युक्ते अंतःकरणं, मनः इत्यादिकम्, अपि च पञ्चज्ञानेन्द्रियाणि। तस्मात् सुषुप्त्यवस्थायाम् अंतःकरणस्य इत्युक्ते सूक्ष्मशरीरस्य यः क्रियाशक्तिप्रधानः अंशो वर्तते सः कारणात्मना न अवतिष्ठते। इत्युक्ते क्रियाशक्तिप्रधानः अंशः कार्यं कुर्वन् तिष्ठति। तस्मादेव सुषुप्त्यवस्थायामपि वयं श्वसितुं पारयामः। इत्युक्ते प्राणाः तत्र जाग्रति इत्यवगन्तव्यं भवति। तस्मात् क्रियाशक्त्यवच्छिन्नः अंशः कारणावस्थां न प्राप्नोति, किन्तु ज्ञानशक्त्यवच्छिन्नस्य अंतःकरणस्य यत् ज्ञानशक्त्यवच्छिन्नम् अंतःकरणं वर्तते तादृशम् अंतःकरणम् इत्युक्ते तादृशं सूक्ष्मशरीरं सवासनस्य वासनाभिः सह, अंतःकरणे वासनाः सन्ति। सर्वाः वासनाः कुत्र तिष्ठन्ति इति चेत् अंतःकरणे तिष्ठन्ति। इत्युक्ते यत्र ज्ञानं भवति, यत्र अनुभवः भवति, तत्रैव वासनाः भवितुमर्हन्ति। ज्ञानानां तत्कृतवासनानां च सामानाधिकरण्यं न्याय्यं भवति इति कृत्वा यत्र ज्ञानं भवति, यत्र अनुभवो भवति, तत्रैव वासना भवति इति वक्तव्यम् अस्ति। तस्मात् ज्ञानं कुत्र भवति इति चेत् अंतःकरणे भवति। अंतःकरणे वृत्तिरूपं ज्ञानं भवति। तस्मात् वासनाः अपि अंतःकरणे एव भवेयुः इत्येव न्याय्यम्। तस्मात्
अंतःकरणे वासनाः सन्ति इति कृत्वा सवासनम् अंतःकरणं कारणावस्थां प्राप्नोति। वासनानाम् आश्रयभूतम् अंतःकरणं कारणावस्थां प्राप्नोति। तस्मादेव तत्र वासनानाम् अभिव्यक्तिरपि न भवति। तस्मिन् काले वासनानाम् उद्भवः तस्मिन् काले न भवति। तद्वैलक्षण्येन स्वप्नावस्थायां वासनानाम् उद्भवो भवति। तस्मादेव वासनामयानि दृश्यानि स्वप्नावस्थायां दृश्यन्ते, किन्तु सुषुप्तिकाले वासनानाम् आश्रयभूतं यदन्तःकरणं वर्तते तदेव कारणावस्थां प्राप्नोति इति कृत्वा तत्र वासनामयानि दृश्यानि द्रष्टुं न शक्यन्ते। कारणात्मना अवस्थाने सति विश्रामस्थानम् इत्युक्ते विश्रामावस्था, जीवस्य विश्रामावस्था सुषुप्त्यवस्था इत्युच्यते। तस्याम् अवस्थायां जीवः विश्रान्तः तिष्ठति। तत्र बृहदारण्यके किञ्चित् वाक्यं वर्तते, तद्यथा अस्मिन्नाकाशे श्येनो वा सुपर्णो वा इत्यादि वाक्यं वर्तते। विपरिपत्यश्रान्तः संहत्य पक्षौ संलयायैव ध्रियते एवमेवायं पुरुषः एतस्मा अन्ताय धावति यत्र सुप्तो न कंचन कामं कामयते न कंचन स्वप्नं पश्यति इति। यथा कश्चन पक्षी श्येनः वा सुपर्णो वा आकाशे इतस्ततः उड्डयनं कृत्वा शान्तो भवति। शान्तः सन् स्वस्य नीडं प्रति आगन्तुम् इच्छति, नीडं प्रति आगच्छति, नीडे विश्रान्तिं प्राप्नोति। तथैव अयमपि पुरुषः जाग्रत्स्वप्नयोः सञ्चरन् शान्तो भवति। शान्तः सन् एताम् अवस्थां प्राप्नोति यत्र कोऽपि विशेषः अनुभवः नास्ति, किमपि विशेषज्ञानं किमपि नास्ति। न किञ्चिदवेदिषम् इति कारणमात्रोपलम्भः सुषुप्तिः। सुषुप्त्यवस्थायां कारणमात्रस्य उपलम्भो भवति, इत्युक्ते कारणमात्रस्य अनुभवो भवति। तत्र किं प्रमाणमिति चेत् सुषुप्तादुत्थितः किं ब्रूते न किञ्चिदवेदिषम् इति। तस्याम् अवस्थायां किञ्चित् न अवेदिषं, मया किञ्चिन्न अनुभूतम् इति कारणमात्रोपलम्भः। कारणभूतं यद् अज्ञानं वर्तते तस्य अनुभवः सुषुप्त्यवस्थायाम् अस्ति इति कृत्वा कारणमात्रोपलम्भः सुषुप्तिः। तत्र जाग्रत्स्वप्नभोग्यपदार्थज्ञानाभावेपि साक्ष्याकारं सुखाकारं
अवस्थाज्ञानाकारञ्च अविद्यायाः वृत्तित्रयम् अभ्युपेयते। तत्र सुषुप्त्यवस्थायां जाग्रत्स्वप्नभोग्यपदार्थज्ञान अभावे अपि जाग्रत्स्वप्नयोः ये भोग्याः पदार्थाः अनुभूयन्ते तेषां पदार्थानां ज्ञानं सुषुप्तौ नास्ति। जाग्रद्भोग्यानां वा स्वाप्नभोग्यानां वा पदार्थानां ज्ञानं सुषुप्तौ नास्ति। तथापि सुषुप्तौ अपि किञ्चित् ज्ञानम् अङ्गीकार्यं भवति। तत् कीदृशं ज्ञानम् इति चेत् त्रिविधं ज्ञानम् अङ्गीकार्यं भवति। ज्ञानम् इत्युक्ते वृत्तिः अङ्गीकार्या भवति इत्यभिप्रायः। सुषुप्तौ अपि वृत्तित्रयम् आचार्यैरङ्गीक्रियते। कीदृशं वृत्तित्रयम् इति चेत् साक्ष्याकारा वृत्तिः अङ्गीक्रियते, सुखाकारम् अपरावृत्तिः सुखाकारावृत्तिः। सुषुप्तौ यत् सुखम् अनुभूयते सुखमहमस्वाप्सम् इति स्मरणं भवति, तस्मात् तत्र सुखाकारावृत्तिः अपि अङ्गीकार्या भवति। अपि च अवस्थाज्ञानाकारावृत्तिः न किञ्चिदवेदिशम् इति या स्मृतिर्भवति तस्याः स्मृतेर्हेतुभूता अवस्थाज्ञानाकारा वृत्तिः। इत्युक्ते अवस्थाज्ञानं विषयीकुर्वाणा वृत्तिः तत्र अङ्गीकार्या भवति। वृत्तित्रयम् अभ्युपेयते। एवं वृत्तित्रयं त्रयः वृत्तयः तत्र अङ्गीक्रियन्ते सुषुप्त्यवस्थायां। किन्तु प्रायः अस्माभिः अन्तःकरणवृत्तयः सर्वत्र अङ्गीक्रियन्ते। जाग्रद्दशायां याः वृत्तयः भवन्ति ताः वृत्तयः अन्तःकरणस्य वृत्तयः भवन्ति। यथा इदानीं मया कश्चन घटः अनुभूयते इति चेत् घटाकारा काचन अन्तःकरणवृत्तिरङ्गीक्रियते। जाग्रद्दशायां वर्तमानाः वृत्तयः प्रायः अन्तःकरणवृत्तयः भवन्ति। किन्तु सुषुप्त्यवस्थायां तु अन्तःकरणं नास्ति। तत्र अन्तःकरणाभावात् एताः वृत्तयः कुत्र अङ्गीक्रियन्ते, कस्य वृत्तयः अङ्गीक्रियन्ते इति चेत् तत्रोच्यते अविद्यायाः वृत्तित्रयम् इति। एताः वृत्तयः अविद्यावृत्तयः इत्युच्यन्ते। इत्युक्ते कारणशरीरभूतायाम् अविद्यायामेव एताः वृत्तयः भवन्ति इत्युच्यते। अविद्यावृत्तयः इति। अन्तःकरणवृत्तिविलक्षणाः वृत्तयः इत्यभिप्रायः। अन्तःकरणवृत्तिविलक्षणाः कारणशरीरभूतायाम् अविद्यायां वर्तमानाः वृत्तयः। एताः तिस्रः वृत्तयः सुषुप्त्यवस्थायाम् अभ्युपेयन्ते। तत्र वृत्तित्रयम् इत्यस्ति, तस्मादभ्युपेयते इति एकवचनं। यदि वृत्तयः इत्युच्यते चेत् अभ्युपेयन्ते।
एवं वृत्तित्रयं पृथक् पृथक् अभ्युपेयते। पृथक् पृथक् तिस्रः वृत्तयः अभ्युपेयन्ते, स्वीक्रियन्ते। एताः वृत्तयः कुतः स्वीक्रियन्ते इति चेत् अस्माकं स्मरणस्य उपपादनार्थं सुप्तादुत्थितस्य यत् स्मरणं भवति, कीदृशं स्मरणं भवति, तत्र स्मरणे अंशत्रयं वर्तते वस्तुतः। सुखमहमस्वाप्सम् इति। अहम् अहम् इत्युक्ते तत्र साक्षी वर्तते, साक्षिणः स्मरणं भवति। साक्षिणः स्मरणं भवति इति चेत् तत्र साक्ष्याकारा वृत्तिः अङ्गीकार्या भवति। अहम् इति यदि साक्षिणः स्मरणं भवति तर्हि सुषुप्तौ साक्ष्याकारा काचिद् वृत्तिः अस्ति इत्येतद् अङ्गीकार्यं भवति। अन्यथा स्मरणं न स्यात्। यदि वृत्तिः नास्ति तर्हि संस्कारः न स्यात्। वृत्तेः संस्कारो जायते। संस्कारः स्मृतिं जनयति इति अस्माकं प्रक्रिया वर्तते। यदि स्मृतिः अस्ति तस्य तेन किम् अवगन्तुं शक्यते इति चेत् संस्कारः अस्ति इति। संस्कारजन्या स्मृतिः। स्मृतेर्लक्षणं किम्? स्मृतेर्लक्षणं किम्? स्वामिनाथ, स्मृतेर्लक्षणं वक्तुं शक्यते किम्? न ज्ञायते किम्? संस्कारमात्रजन्यं ज्ञानं स्मृतिः इति तर्कसङ्ग्रहे स्मृतेर्लक्षणमुक्तं वर्तते। संस्कारमात्रजन्यं ज्ञानं स्मृतिः इति। संस्कारमात्रजन्यं ज्ञानं भवति स्मृतिः। इत्युक्ते तत्र अन्येषु ज्ञानेषु अन्यानि करणानि अपेक्षितानि भवन्ति, किन्तु स्मृतौ संस्कारः एव अपेक्षितो भवति। तत्र इन्द्रियसंप्रयोगः अपेक्षितो नास्ति। यः संस्कारः अस्ति तस्य उद्भवः यदा भवति तदा स्मरणम् इत्युच्यते। यथा पूर्वं मया यद्दृष्टं तस्य संस्कारः मम अंतःकरणे वर्तते। सः संस्कारः इदानीं यदा उद्भूतो भवति तदा स्मरणम् इत्युच्यते। इति संस्कारमात्रजन्यं ज्ञानं स्मृतिः इति स्मृतेर्लक्षणं तत्र कृतं वर्तते। तत्र संस्कारमात्रम् इति कुतः उच्यते? संस्कारजन्यं ज्ञानं स्मृतिः इति कुतो नोच्यते इति कश्चन पृच्छति तत्र न्यायशास्त्रे। तदा कश्चन वदति, तदा सिद्धान्ती तत्र ब्रूते, प्रत्यभिज्ञायाम् अतिव्याप्तिवारणार्थं संस्कारमात्रजन्यं ज्ञानं स्मृतिः इत्युच्यते इति। प्रत्यभिज्ञा इति अन्यत् किञ्चित् ज्ञानं भवति। प्रत्यभिज्ञा इत्युक्ते यदि कञ्चन इदानीं पश्यामि चेत् मम एवं ज्ञानं भवति, सोऽयं घटः इति, अथवा सोऽयं देवदत्तः इति। सोऽयं देवदत्तः इति यज्ञानं वर्तते तज्ज्ञानं प्रत्यभिज्ञा इत्युच्यते। ह्यः कश्चन देवदत्तो मया दृष्टः, स एव देवदत्तः इदानीं मया दृश्यते चेत् तत्र दर्शनसमये एव मम इत्थं ज्ञानं जायते, सोऽयं देवदत्तः इति। ह्यः दृष्टः देवदत्तः एव अयं देवदत्तः इति ज्ञानं जायते। ईदृशं ज्ञानं
प्रत्यभिज्ञा इत्युच्यते। प्रत्यभिज्ञा इति प्रत्यभिज्ञायाम् अपि संस्कारः अस्ति। प्रत्यभिज्ञा अपि संस्कारजन्यं भवति, किन्तु प्रत्यभिज्ञा संस्कारमात्रजन्यं न भवति। कुतः इति चेत् तत्र इन्द्रियसंप्रयोगः अप्यस्ति। इन्द्रियसंप्रयोगः अपि कारणत्वेन तत्र वर्तते इति कृत्वा इन्द्रियसंप्रयोगसहितसंस्कारजन्यं ज्ञानं भवति प्रत्यभिज्ञा। तस्मात् यदि संस्कारजन्यं ज्ञानं स्मृतिः इत्युच्यते तर्हि प्रत्यभिज्ञायामपि स्मृतेर्लक्षणम् अतिव्याप्तं भवति। अवगम्यते खलु? तस्मात् तत्रोच्यते प्रत्यभिज्ञायाम् अतिव्याप्तिवारणाय संस्कारमात्रं ज्ञानम् इति मात्रपदम् इति। संस्कारमात्रजन्यं ज्ञानं स्मृतिः इति स्मृतेर्लक्षणम्। तस्मात् मम अहम् इति स्मृतिर्भवति। सुप्तादुत्थितस्य अहम् इति स्मृतिर्भवति। सा स्मृतिः अनुभवपूर्विका भवति। या स्मृतिः सा अनुभवपूर्विका इति व्याप्तिर्वर्तते। तस्मात् साक्षिणः या स्मृतिर्भवति तस्याः स्मृतेरुपपादनार्थं कश्चन संस्कारः स्वीकार्यो भवति। सः संस्कारः कथं भवति इति चेत् संस्कारः वृत्तिजन्यः भवति। मनसि या वृत्तिरुदेति सा वृत्तिरेव संस्कारमादधाति। तस्मात् तस्य संस्कारस्य सिद्ध्यर्थं काचन वृत्तिः स्वीकार्या भवति। तदाकारा काचिद् वृत्तिः स्वीकार्या भवति। इत्युक्ते संस्कारस्य यः विषयः स्मृतेः यः विषयः सः एव संस्कारस्यापि विषयः स्यात्। संस्कारस्य यः विषयः सः एव वृत्तेरपि विषयः स्यादिति तदाकारा स्मृत्याकार समानाकारा काचित् वृत्तिः अंगीकार्या भवति। तस्मात् मम स्मृतिः कथं जायते इति चेत् अहम् इति स्मृतिर्जायते इति चेत् तत्र साक्ष्याकारा वृत्तिरंगीकार्या भवति। इति साक्ष्याकारा एका वृत्तिः। अपि च मम अज्ञानस्यापि स्मरणं भवति न किञ्चिदवेदिशम् इति। अज्ञानस्य स्मृतिर्भवति इति चेत् सुषुप्तौ अज्ञानाकारा वृत्तिरंगीकार्या भवति। अज्ञानाकारा इत्युक्ते अवस्थाज्ञानाकारा इत्युक्ते सा वृत्तिः मूलाज्ञानाकारा न भवति। सुषुप्तौ कीदृशम् अज्ञानम् अस्माभिरनुभूयते इति चेत् अवस्थाज्ञानम् अस्माभिरनुभूयते। सुषुप्त्यवस्था प्रयोजकं यदज्ञानं वर्तते तत् अज्ञानम् अवस्थाज्ञानम् इत्युच्यते। तत् अज्ञानम् अस्माभिरनुभूयते। तस्मात् तत्र अज्ञानाकारा वृत्तिः अभ्युपेया भवति। तस्मादेव तस्य स्मृतिः उपपादयितुं शक्यते। अपि च तृतीया वृत्तिः सुखाकारा वृत्तिः। कुतः अस्माभिः जाग्रद्दशायां सुखम् अस्वाप्सम् इति सुखं स्मर्यते। सुखस्य स्मृतिर्भवति इति चेत् तत्र सुखाकारा वृत्तिरप्यस्ति इति
सुखाकारा वृत्तिरपि कल्पनीया भवति। एवं वृत्तित्रयम् अभ्युपेयते। इदानीम् अन्यत् किञ्चित् चोद्यं भवति वृत्तित्रयविषये। कुतः वृत्तित्रयम् अङ्गीक्रियते? पृथक् पृथक् वृत्तित्रयं तिस्रः वृत्तयः कुतः अङ्गीक्रियन्ते? विशिष्टा एका एव वृत्तिः कुतो नाङ्गीक्रियते इति प्रश्नः। यथा जाग्रद्दशायाम् अस्माकं यदि कश्चन अनुभवो भवति, मया इदानीं घटः दृश्यते, मया घटो दृष्टः, मया घटो दृष्टः इत्यत्र अस्माभिः एका एव वृत्तिः स्वीक्रियते। तस्याम् एकायामेव वृत्तौ विशेषणत्रयं वर्तते। मया इत्यत्र अहम्, अहमाकार, अहम् इति एकं विशेषणं, घटः इति अपरं विशेषणम्। एवं विशिष्टा एका एव वृत्तिः स्वीकर्तुं शक्यते। यथा मया इदानीं अयं पीठः, इदं पुस्तकम्, इदं यन्त्रम् अपि मया दृश्यते इति एका एव वृत्तिरस्ति। एकस्यामेव वृत्तौ त्रयः वा चत्वारः वा विषयाः मया अनुभूयन्ते। तत्र पृथक् पृथक् वृत्तयः कल्पनीयाः न भवन्ति। यदा युगपदे वा मया त्रयो वा चत्वारो वा विषयाः युगपदे वा अनुभूयन्ते, तत्र पृथक्तया वृत्तीनां कल्पनं न अपेक्षितं भवति। एका एव वृत्तिः कल्पयितुं शक्यते। अनेकैः विषयैः विशिष्टा एका एव वृत्तिः कल्पयितुं शक्यते। तथैव स्वप्नावस्थायामपि न स्वप्नावस्थायां सुषुप्त्यवस्थायामपि विशिष्टा एका एव वृत्तिः कुतो नाङ्गीक्रियते इति चोद्यम्। इत्युक्ते मया अहं सुखम् अस्वाप्सं न किञ्चिदवेदिषम् इति एका एव वृत्तिः कुतो नाङ्गीक्रियते इति चोद्यम्। तत्र पृथक् पृथक् साक्ष्याकारा एका वृत्तिः, अविद्याकारा अपरा वृत्तिः, सुखाकारा अपरा वृत्तिः इति पृथक्तया वृत्तित्रयं कुतो कल्प्यते, कुतः कल्प्यते इति कश्चन पृच्छति। तत्र इदम् उत्तरम्। यदा अहङ्कारः अस्ति, यदा अहङ्कारः अस्ति, तत्र अहङ्कारः इत्युक्ते अन्तःकरणम् इत्यभिप्रायः। यदा अन्तःकरणं वर्तते तदा अस्माभिः विशिष्टा एका एव वृत्तिः अभ्युपेतुं शक्यते। किन्तु यदा अहङ्कारः नास्ति तत्र विशिष्टा एका एव वृत्तिः अभ्युपगन्तुं न शक्यते इति तस्य उत्तरम्। अहङ्काराभावाच्च न एका विशिष्टवृत्तिः। सुषुप्तौ अहङ्कारः नास्ति, अन्तःकरणं नास्ति, तस्मात् तत्र एका एव विशिष्टा वृत्तिः, अज्ञान सुख साक्षी, एतत् त्रितय विशिष्टा एका एव वृत्तिः तत्र अङ्गीकर्तुं न शक्यते इति उत्तरम्।
तत्र कश्चन एवं ब्रूयात् सुषुप्तौ अहङ्कारः कुतो नाङ्गीक्रियते इत्युक्ते विशिष्टवृत्तेरुपपादनार्थं तत्र अहङ्कारः अङ्गीक्रियताम् इति कश्चन ब्रूयात्। तदा सिद्धान्ती ब्रूते यदि अहङ्कारः तत्राप्यङ्गीक्रियते तर्हि सुषुप्त्यभावप्रसङ्गाच्च तत्र सुषुप्तिरेव न स्यात्। यदि सुषुप्तौ अहङ्कारः अङ्गीक्रियते अन्तःकरणम् अस्तीत्यङ्गीक्रियते तर्हि सा सुषुप्त्यवस्था इत्येव न वक्तुं शक्येत। तस्य सुषुप्तित्वव्याघातो भवेत्। यस्याम् अवस्थायाम् अहङ्कारः नास्ति तादृशी अवस्था एव सुषुप्त्यवस्था भवति। तस्मात् तत्र यदि वृत्तित्रय विशिष्टवृत्तेरुपपादनार्थम् अहङ्कारः अङ्गीक्रियते तदा तस्याः सुषुप्त्यवस्था व्याघातो भवेत्। सुषुप्त्यवस्थात्वव्याघातो भवेत् इति कृत्वा तत्र अहङ्कारः अभ्युपगन्तुं न शक्यते। इदानीं स्थापयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।